ॐ श्रीमहागणाधिपते नमः श्रीमहासरस्वत्यै नमः श्रीमात्रे नमः श्रीगुरुभ्यो नमः हरिः ॐ श्रीदेवी खड्गमालास्तोत्रं देवीप्रार्थना हरिकारासनगर्भितादलसिखा सौ क्लीं कलां बिभ्रती सौवर्णाम्बरधारिणी वरसुधा धौतां त्रिनेत्रोज्ज्वला वन्दे वन्दे पुस् कपाशमङ्कुशधरां सद्भ्रूषितां उज्ज्वलां त्वां गौरी त्रिपुरां परात्परकला श्रीचक्रसञ्चारिणी श्रीचक्र सञ्चारिणी ॐ अस्य श्रीशुद्धशक्तिमालामहामन्त्रस्य उपस्थेन्द्रियाधिष्ठायी वरुणादित्यऋषयः देवी गायत्री छन्दः सात्विकककारभट्टारकपीठस्थितकामेश्वराङ्गनिलया का महाकामेश्वरी श्रीललितापराभट्टारिका देवता ऐं बीजं क्लीं शक्तिः सौः कीलकम् मम खड्गसिद्ध्यर्थे सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः ध्यानं तादृशं खड्गमाप्नोति येन हस्तस्ति वै अष्टादशमहाद्वीप साम्रा भविष्यति आरक्ताभां त्रिनेत्रामरुणिमवसनां रत्नताटङ्करम्यां हस्तां भोजैः सपशाङ्कुशमधनधनुःसायिकैर्विस्फुरन्ती आपीनोत्तुङ्गवक्षोरुह विलुठतारहारोज्ज्वलाङ्गीं ध्यायेदम्बोरुहस्ताम् अरुणिमवसनाम् ईश्वरीम् ईश्वरीणां लमिथ्यादि पञ्चपूजां कुर्यात् यथाशक्तिमूलमन्त्रं जपेत् लं पृथ्वी तत्त्वात्मिकायै श्रीललिता त्रिपुरसुन्दरी परा भट्टारिकायै गन्धं परिकल्पयामि नमः हम् आकाशतत्त्वात्मिकायै श्रीललिता त्रिपुरसुन्दरि पराभट्टारिकायै पुष्पं परिकल्पयामि नमः यं वायुतत्त्वात्मिकायै श्रीललिता त्रिपुरसुन्दरि पराभट्टारिकायै धूपं परिकल्पयामि नमः रं तेजस्तत्त्वात्मिकायै नुँ. श्रीललिता त्रिपुरसुन्दरि पराभट्टारिकायै दीपं परिकल्पयामि नमः त्वम् अमृततत्त्वात्मिकायै श्रीललितात्रिपुरसुन्दरी पराभट्टारिकायै अमृतनैवेद्यं परिकल्पयामि नमः सं श्रीललितात्रिपुरसुन्दरी पराभट्टारिकायै त्रिपुरसुन्दरी परा ताम्बूलादिसर्वोपचारान् परिकल्पयामि नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ॐ नमस्त्रपुरसुन्दरी ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ॐ नमस्त्रपुरसुन्दरी ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ॐ नमस्त्रपुरसुन्दरी हृदयदेवी शिरोदेवी शिखादेवी कवचदेवी नेत्रदेवी अस्त्रदेवी कामेश्वरी भगमालिनी नित्यक्लिङ्गे भेरुण्डे वह्निवासिनी महावज्रेश्वरी शिवधूती त्वरिते कुलसुन्दरी नित्ये नीलपताके विजये सर्वमङ्गले ज्वालामालिनी चित्रे महा नित्ये परमेश्वर परमेश्वरि मित्रेशमयि षष्ठीशमयि उड्डीशमयि चर्यानाथमयि लोपामुत्रमयि अगस्मयि कालतापशमयि धर्माचार्यमयि मुक्तकेशीश्वरमयि दीपकलानथमयि विष्णुदेवमयी प्रभाकरदेवमयी तेजोदेवमयी मनोजदेवमयी कल्याणदेवमयी वासुदेवमयी रत्नदेवमयी श्रीरामानन्दमयि सिद्धे लघिमासिद्धे सिद्धे महिमा सिद्धे ईशित्वसिद्धे वसित्वसिद्धे प्राकाम्यसिद्धे भुक्तिसिद्धे इच्छासिद्धे प्राप्तिसिद्धे सर्वकामसिद्धे ब्राह्मी माहेश्वरी कौमारी वैष्णवी वा वाराही माहेन्द्री चामुण्डे महालक्ष्मी सर्वसङ्क्षोभिणि सर्वविद्राविणे भी सर्वा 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 सर्वाकर्षिणे सर्ववशङ्करि सर्वान्मादिनि सर्वमहाङ्कुशे सर्वखेचरे सर्वबीजे सर्वयोने सर्वत्रिखण्डे त्रैलोक्यमोहनचक्रस्वामिनि प्रकटयोगिनी काणी बुद्धियाकर्षिणी अहंकाराकर्षिणी शब्दकर्षिणी स्पर्शाकर्षिणी रूपाकर्षिणी रसाकर्षिणी गंधाकर्षिणी चित्ताकर्षिणी धैर्याकर्षिणी स्मृत्याकर्षिणी नामाकर्षिणी बीजाकर्षिणी आत्माकर्षिणी अमृताकर्षिणी శరీరాకర్షిణి సర్వాశ పరిపూరగ చక్రస్వామిని గుప్తయోగిని అనంగక అనంగ అనంగదనే అనంగ అనంగ మదనే మదనాతురే అనంగ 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 రేఖే అనంగరే అనంగేగిని చక్రస్వామిని గుప్తతర యోగిని सर्व संचो सर्वाकर्षिणी सर्व विद्रा सर्वस्तंभिनी सर्व कर्षनि सर्वरंजनी ह्लाजनि सर्व सम्मोहिनि सर्वस्थम भिनि सर्व ज्रुभिनि सर्व सर्वार्धसाधिके सर्व संपत्ति पूर्णि सर्व मंत्रमयि संप्रदाय योगि सर्वसिद्धिप्रदे सर्वसम्पत्प्रदे सर्वप्रियङ्करी सर्वमङ्गलकारिणि सर्वकामप्रदे सर्वदुःखविमोचनी सर्वमृत्युप्रशमनि सर्वविघ्ननिवारिणि सर्वाङ्गसुन्दरी सर्वसौभाग्यदायिनि सर्वार्धसाधकचक्रस्वामिनि कुलोत्तीर्णयोगिनि सर्वज्ञे सर्वशक्ते सर्वैश्वर्यप्रदायिनि सर्वज्ञानमयी सर्वव्याधिविनाशिनि सर्वाधारस्वरूपे सर्वपापहरे सर्वानन्दमयी सर्वरक्षास्वरूपिणि सर्वेक्षितफलप्रदरे सर्वरक्षाकरचक्रस्वामिनि निगर्भयोगिनी वशिनि कामेश्वरी मोदिनी विमले अरुणे जेनी सर्वेश्वरी सर्वरो चक्रस्वामिनी सर्वरोगहरचक्रस्वामिनि रहस्ययोगिनी भाणिनी चापिनी पाशिनी अंकुशिनी महाकामेश्वरी महावज्रेश्वरी ಮಹಾಭಾಗಾಮalini ಸರ್ವಸಿದ್ಧಿಪ್ರದ ಚಕ್ರಸ್ವಾಮಿನಿ ಅತಿರಹಸ್ಯ ಯೋಗಿನಿ ಶ್ರೀ ಶ್ರೀ ಮಹಾ ಭಟ್ಟಾರಿಕೆ ಸರ್ವಾನಂದಮಯ ಚಕ್ರಸ್ವಾಮಿನಿ ಪರಾ ಪರರಹಸ್ಯ ಯೋಗಿನಿ त्रिपुरे त्रिपुरेशी त्रिपुरसुन्दरी त्रिपुरवासिनी त्रिपुराश्री त्रिपुरमालिनी त्रिपुरसिद्धे त्रिपुराम्बा महात्रिपुरसुन्दरी त्रिपुरसुन्दरी महामाहेश्वरी महामहाराज्ञी महामहाशक्ते महामहागुप्ते महामहाज्ञप्ते महामहानन्दे महामहास्कन्धे महामहाशये महामहा श्रीचक्रनगरसाम्राज्ञी नमस्ते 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 नमः फलश्रतीः एषा विद्या महासिद्धिधायिनी स्मृतिमात्रतः अग्निवातमहाक्षोभे राजा राष्ट्रस्य विप्लवे लुण्ठने तस्करभये सङ्ग्रामे सैलप्लवे समुद्रयान भूतप्रेताधिके भये अपस्मारचरव्याधिमृत्युक्षामादिजे भये चाकिनी पोतनायक्षरक्षः कोष्माण्डजे भये मित्रभेदे ग्रहभये व्यसनेष्वाविचारिके अन्येष्वपि च दोषेषु मालामन्त्रं स्मरेन्नरः तादृशं खड्गमाप्नोति येन हस्तस्ति तेन वै अष्टादशमहाद्वीप साम्राट् भोक्ता भविष्यति साक्षात् शिवमयो भवेत् आपत्काले नित्यपूजां विस्तारात् कुरुमारभेत् एकवारं जपध्यानं सर्वपूजाफलं लभेत् नवावरणदेवीनां ललितायामहोचनः एकत्र गणनारूपो वेदवेदाङ्गगोचरः सर्वागमरः स्याद्धस्मरणात्मापनाशिनी ललिताया महेशान्या माला विद्या महीयसी नरवस्यं नरेन्द्राणां वश्यं नारीवशङ्करम् अणिमादिगुणैश्वर्यं रञ्जनं पापभञ्जनं तत्तदावरणस्थायि देवतावृन्दमन्त्रकं मालामन्त्रं परं गुह्यं परं धामप्रकीर्तितम् शक्तिमाला पञ्चथा स्यात् शिवमाला च तादृशी तस्माद् गोप्यतराद्गोप्यं रहस्यं भुक्तिमुक्तिदम् इति श्रीवामकेश्वरतन्त्रे श्री, श्री उमामहेश्वरसंवादे श्रीदेवि खड्गमालास्तोत्ररत्नम्